सर्वेभ्यः नमो नमः। सुप्रभातं च। अद्य भारतीये नाट्यशास्त्रे चारीविधानं नाम 10 अध्यायं शृणुमः। एवं पादस्य जङ्घाया ऊरुः कट्यास्तथैव च समानकरणाच्चेष्टा चारीति परिकीर्तिता विधानोपगताश्चार्यो व्यायश्चन्ते परस्परं यस्मादङ्गसमायुक्तास्तस्मात् व्यायाम उच्यते। एकपादप्रचारो यः सा चारीत्यभिसंज्ञिता द्विपादक्रमणं यत्तु करणं नाम तद्भवेत्। करणानां समायोगः खण्ड इत्यभिधीयते। खण्डे स्त्रिभिश्चतुर्भिर्वा संयुक्तेर्मण्डलं भवेत्। चारीभिः प्रसृतं नृत्तं चारीभिश्चेष्टितं तथा चारीभिः शस्त्रमोक्षश्च चार्यो युद्धे च कीर्तिता। यदेतत् प्रस्तुतं नाट्यं तच्चारीष्वेव संस्थितं न हि चार्या विना किञ्चिन् नाट्येङ्गं सम्प्रवर्तते। तस्माच्चारी विधानस्य सम्प्रवक्ष्यामि लक्षणं। यायस्मिंस्तु यथा योज्या नृत्ये युद्धे गतौ तथा समपादा स्थिता वर्ता शकटा स्यात् तथैव च अध्यर्थिका पाशगतिर्विच्छ्यवा च तथा परा। एडका क्रीडिता बद्धा ह्यूरुद्वृत्ता तथार्डिता उत्स्पन्दिता धजनिता स्यन्दिता चापस्यन्दिता समोत्सारितमत्तल्ली मत्तल्ली चेति षोडश। एता भौम्यः स्मृताश्चार्यः शृणुता काशिकीः पुनः। अतिक्रान्ता ह्यपक्रान्ता पार्श्वक्रान्ता तथैव च ऊर्ध्वजानुश्च सूची च तथा नूपुरपादिका दोलापादा तथा क्षिप्ताप्याविद्धोद्वृत्तसज्ञिते विद्युद्भ्रान्ताप्यलाता च भुजङ्गत्रासिता तथा मृगप्लुता च दण्डा च भ्रमरी चेति षोडश। आकाशिक्य स्मृता ह्येता लक्षणं च निबोधत। पदैर्निरन्तरकृतैस्तथा समनखैरपि समपादा तु साचारी विज्ञेया स्थानसंश्रया भूमिखृष्टेन पादेन कृत्वाभ्यन्तरमण्डलं पुनरुत्सारयेदन्यं स्थिता वर्ता तु सा स्मृता। न षण्णाङ्गस्तु चरणं प्रसार्य तलसञ्जरम् उद्वाहितमुरः कृत्वा शकटास्यां प्रयोजयेत्। सव्यस्य पृष्ठतो वामश्चरणस्तु यदा भवेत् तस्यापसर्पणं चैव ज्ञेया साध्यर्थिका बुधैः। पादः प्रसारितः सव्यः पुनश्चैवापसर्पितः वामः सव्यापसर्पी च चाशगत्यां विधीयते। विच्यवात् समपादाय विच्यवां सम्प्रयोजयेत्। निकुट्टयं स्थलाग्रेण पादस्य धरणीतलं तलसञ्जरपादाभ्यामुत्प्लुत्य पतनं तु तत् पर्यायशश्च क्रियते। सैडका क्रीडिता स्मृता अन्योन्यजङ्घा संवेधात् कृत्वा तु स्वस्तिकं ततः ऊरुभ्यां वलनं यस्यात् सा बद्धा चार्युता हृता। तलसञ्जरपादस्य पार्ष्णिर्बाह्योन्मुखी यदा जङ्घाञ्चिता तथोद्वृत्ता ऊरुद्वृत्तेति सा स्मृता। अग्रतः पृष्ठतो वापि पादोऽग्रतलसञ्जरः द्वितीयपादनिर्घृष्टो यस्यां स्यादड्डिता तु सा। शनिः पादो निवर्तेत बाह्येनाभ्यन्तरेण च यद्रेचकानुसारेण
सा चार्युत्स्पन्दिता स्मृता मुष्टिहस्तश्च वक्षस्थः कारुण्यश्च प्रवर्तितः तलसञ्चरपादश्च जनिताचार्युदाहृता पञ्चतालान्तरं पादं प्रसार्यस्यन्दितान्यसेत् द्वितीयेन तु पादेन तथा पश्यन्दितामपि तलसञ्चरपादाभ्यां घूर्णमानोपसर्पणैः समुत्सारितमत्तल्लि व्यायामे समुदाहृता उभाभ्यामपि पादाभ्यां घूर्णमानोपसर्पणैः उद्वेष्टितापविद्धिश्च हस्तैर्मत्तल्युदाहृता एता भौम्यस्मृताश्चार्यो नियुद्धकरणाश्रयाः आगाशिकीनां चारीणां सम्प्रवक्ष्यामि लक्षणम् कुञ्चितं पादमुत्क्षिप्य पुरतः सम्प्रसारयेत् उत्क्षिप्य पादयेत् चैनम् अतिक्रान्ता तु सा स्मृता ऊरुभ्यां वलनं कृत्वा कुञ्चितं पादमुद्धरेत् पार्श्वे विनिक्षिपेत् चैनम् अपक्रान्ता तु सा स्मृता कुञ्चितं पादमुत्क्षिप्य जानुस्तनसमं न्यसेत् उद्घट्टितेन पादेन पार्श्वक्रान्ता विधीयते कुञ्चितं पादमुत्क्षिप्य जानुस्तनसमं न्यसेत् द्वितीयं चक्रमात् स्तब्धम् ऊर्ध्वजानुरसौ स्मृता कुञ्चितं पादमुत्क्षिप्य जानूर्ध्वं सम्प्रसारयेत् पादयेच्चाग्रयोगेन सा सूची परिकीर्तिता पृष्ठतो ह्यञ्चितं कृत्वा पादमग्रतलेन तु द्रुतं निपातयेत् भूमौ चारीनूपुरपादिका कुञ्चितं पादमुत्क्षिप्य पार्श्वात् पार्श्वं तु दोलयेत् पादयेदञ्चितं चैव दोलापादा तु सा स्मृता कुञ्चितं पादमुत्क्षिप्य चाक्षिप्य त्वञ्चितं न्यसेत् जङ्घास्वस्तिकसंयुक्तम् आक्षिप्ता नाम सा स्मृता स्वस्तिकस्याग्रतः पादः कुञ्चितश्च प्रसारितः निपतेदञ्चिताविद्धम् आविद्धा नाम सा स्मृता पादमाविद्धमावेष्ट्य समुत्प्लुत्य निपातयेत् परिवृत्य द्वितीयं च सोद्वृत्ताचार्युदाहृता पृष्ठतो वलितं पादं शिरोघृष्टं प्रसारयेत् सर्वतो मण्डलाविद्धं विद्युद्भ्रान्ता तु सा स्मृता पृष्ठप्रसारितः पादो वलितोऽभ्यन्तरीकृतः पार्ष्णिप्रपतितश्चैव ह्यलादा सम्प्रकीर्तिता कुञ्चितं पादमुत्क्षिप्य त्रिस्रमूरुं विवर्तयेत् कटीजानुविवर्ता च भुजङ्गत्रासिता भवेत् अधिक्रान्तक्रमं कृत्वा चोत्प्लुत्य विनिपातयेत् जङ्घाञ्चितोपरिक्षिप्ता साज्ञेया हरिणप्लुता नूपुरं चरणं कृत्वा पुरतः सम्प्रसारयेत् क्षिप्तमाविद्धकरणं दण्डपादात् सा स्मृता अधिक्रान्तक्रमं कृत्वा त्रिकं तु परिवर्तयेत् द्वितीयपादभ्रमणात् तलेन भ्रमरी स्मृता आकाशिक्य स्मृता ह्येता ललिताङ्गक्रियात्मिकाः वज्रासि शस्त्राणां प्रयोक्तव्या विमोक्षणे अग्रगौ पृष्ठगौ वापि ह्यनुगौ वापि योगतः पादयोस्तु द्विजाहस्तौ कर्तव्यौ नाट्ययोक्तृभिः यतः पादस्ततो हस्तो यतो हस्तस्ततस्त्रिकम् पादस्य निर्गमं कृत्वा तथोपाङ्गानि योजयेत् पादचार्यां यथा पादो धरणीमेव गच्छति एवं हस्तश्चरित्वा तु कटीदेशं समाश्रयेत् एताश्चार्यो मया प्रोक्ता
ललिताङ्गक्रियात्मिकाः स्थानान्यासां प्रवक्ष्यामि सर्वशास्त्रविमोक्षणे। वैष्णवं समपादं च वैशाखं मण्डलं तथा प्रत्यालीढं तथा लीढं स्थानान्येतानि षण्ड्रमा। द्वौ तालावर्धतालश्च पादयोरन्तरं भवेत् तयोः समस्थितस्त्वेगस्त्रिश्रः पक्षस्थितो परः किञ्चिदञ्चितजङ्घं च सौष्ठवाङ्गः पुरस्कृतं। वैष्णवस्थानमेदद्धि विष्णुरत्राधिदैवतं स्थानेनानेन कर्तव्यः सल्लाभस्तु स्वभावजः। नानाकार्यान्तरोपेतैर्नृभिरुत्तममध्यमैः चक्रस्य मोक्षणे चैव धारणे धनुषस्तथा धैर्योदात्ताङ्गलीलासु तथा क्रोधे प्रयोजयेत्। इदमेव विपर्यस्तं प्रणयक्रोधयिष्यते उपालम्भकृते चैव प्रणयोद्वेगयोस्तथा शङ्गासूयोग्रता चिन्तामतिस्मृतिषु चैव हि दैन्ये चपलतायां च गर्वाभीष्टेषु शक्तिषु। शृङ्गाराद्भुतबीभत्स वीरप्राधान्ययोजितं समपादे समौपादौ तालमात्रान्तरस्थितौ स्वभावसौष्ठवोपेतौ ब्रह्माचात्राधिदैवतम्। अनेन कार्यं स्थानेन विप्रमङ्गलधारणं रूपणं पक्षिणां चैव परं कौतुकमेव च। खस्थानां स्यन्दनस्थानां विमानस्थायिनामपि लिङ्गस्थानां व्रतस्थानां स्थानमेतत्तु कारयेत्। तालास्त्रयोऽर्थतालश्च पादयोरन्तरं भवेत् तालां स्त्रीनर्धतालांश्च निषण्णोरु प्रकल्पयेत्। त्रिश्रौ पक्षस्थितौ चैव तत्र पादौ प्रयोजयेत्। वैशाखस्थानमेदद्धि स्कन्दश्चात्राधिदैवतं स्थानेनानेन कर्तव्यमश्वानां वाहनं बुधैः व्यायामनिर्गमश्चैव स्थलपक्षिनिरूपणं शरासनसमुत्क्षेपं व्यायामकृतमेव च। रेचकेषु च कर्तव्यम् इदमेव प्रयोक्तृभिः ऐन्द्रीतु मण्डले पादौ छन्दुस्तालान्तरस्थितौ त्रिस्रौ पक्षस्थितौ चैव कडिजानुसमौ तथा। धनुर्वज्राणि शस्त्राणि मण्डलेन प्रयोजयेत् वाहनं कुञ्जराणां तु स्थूलपक्षिनिरूपणम्। अस्यैव दक्षिणं पादं पञ्चतालान् प्रसार्यतु आलीढं स्थानकं कुर्यात् रुद्रश्चास्याधिदैवतम्। अनेन कार्यं स्थानेन वीररौद्रकृतं तु यत् उत्तरोत्तरसङ्कल्पो रोषामर्षकृतश्च यः मल्लानां चैव सम्भेडः शत्रूणां च निरूपणं तथाभिद्रवणं चैव शस्त्राणां चैव मोक्षणं कुञ्जितं दक्षिणं कृत्वा वामपादं प्रसार्य च आलीढपरिवर्तस्तु प्रत्यालीढमिति स्मृतम्। आलीढसंहितं शस्त्रं प्रत्यालीढेन मोक्षयेत् नानाशस्त्रविमोक्षो हि कार्योऽनेन प्रयोक्तृभिः। न्यायाश्चैवात्र विज्ञेयाश्चत्वारः शस्त्रमोक्षणे भारतः सात्वतश्चैव वार्षगण्योदकैशिकः। भारते तु कडिच्छेद्यं पादच्छेद्यं तु सात्वते वार्षगण्ये ह्युरश्चेद्यं शिरश्चेद्यं तु कैशिके। एभिः प्रयोक्तृभिर्न्यायैर्नानाचारी समुत्थितैः प्रविचाराः प्रयोक्तव्या नानाशस्त्रविमोक्षणे। न्यायाश्रुतैरः
अङ्गहारैः न्यायाचैव समुत्थितैः यस्माद्युद्धानि वर्तन्ते तस्मान्न्यायाः प्रकीर्तिताः वामहस्ते विनिक्षिप्य खेडगं दक्षिणेन च शस्त्रमादाय हस्तेन प्रविचारमथाचरेत् प्रसार्य च करौ सम्यक् पुनराक्षिप्य चैव हि खेडगं भ्रामयेत् पश्चात् पार्श्वात् पार्श्वं मथापि च शिरः परिगमश्चापि कार्यः शास्त्रेण योक्तृभिः कपोलस्यान्तरे चापि शस्त्रस्योत्खट्टनं तथा पुनश्च खड्गहस्तेन ललितोद्वेष्टनेन च खेडकेन च कर्तव्यः शिरः परिगमो बुधैः एवं प्रचारः कर्तव्यो भारते शस्त्रमोक्षणे सात्वते च प्रवक्ष्यामि प्रविचारं यथाविधि स एव प्रविचारस्तु शस्त्रखेडकयोः स्मृतः केवलं पृष्ठतः खड्गं कर्तव्यं खलु सात्वते गदिश्च वार्षगण्येऽपि सात्वतेन क्रमेण तु खड्गखेडकयोश्चापि भ्रमणं संविधीयते शिरः परिगमस्तद्वत् शस्त्रस्येह भवेत् तथा पुरस्युद्वेष्टनं कार्यं शस्त्रस्यांसेऽथवा पुनः भारते प्रविचारो यः कर्तव्यः स तु कैशिके विभ्रमय्यत्तथा शस्त्रं केवलं मूर्ध्नि पातयेत् प्रविचारः प्रयोक्तव्याः ह्येवमेतेऽङ्गलीलया धनुर्वज्रासि शस्त्राणां प्रयोक्तव्या विमोक्षणे न भेद्यं नापि च छेद्यं न चापि रुधिरश्रुतिः रङ्गेन प्रहरणे कार्यं न चापि व्यक्तखादनं संज्ञामात्रेण कर्तव्यं शस्त्राणां मोक्षणं बुधैः अथवाभिनयोपेतं कुर्याच्छेद्यं विधानतः अङ्गसौष्ठवसम्पन्नैरङ्गहारैर्विभूषितं व्यायामं कारयेत् सम्यक् लयतालसमन्वितं सौष्ठेव हि प्रयत्नस्तु कार्यो व्यायामवेदिभिः सौष्ठवं लक्षणं प्रोक्तं वर्तनक्रमयोजितं शोभा नित्यं हि सौष्ठवं समुपाश्रिता न हि सौष्ठवहीनाङ्गः शोभते नाट्यनृत्तयोः अचञ्चलमकुब्जं च सन्नगात्रं तथैव च नात्युच्छं चलपादं च सौष्ठवेगं प्रयोजयेत् कटीकर्णौ समौ यत्र कूपरोंसश्चिरस्तथा समुन्नतमुरश्चैव सौष्ठवं नाम तद्भवेत् अत्र नित्यं प्रयत्नो हि विधेयो मध्यमोत्तमैः नाट्यं नृत्तं च सर्वं हि सौष्ठवे सम्प्रतिष्ठितं कटीनाभिचरौ हस्तौ वक्षश्चैव समुन्नतम् वैष्णवं स्थानमित्यङ्गं चतुरश्रमुदाहृतम् परिमार्जनमादानां सन्धानं मोक्षणं तथा धनुषस्तु प्रयोक्तव्यं करणं तु चतुर्विधं प्रमार्जनं परामर्श आदानं ग्रहणक्रिया सन्धानं शरविन्यासो विक्षेपो मोक्षणं भवेत् तैलाभ्यक्तेन गात्रेण यवागुमृदितेन च व्यायामं कारयेद्धीमान् भित्तावाकाशिके तथा योग्यायामातृका भित्तिस्तस्माद्भित्तिं समाश्रयेत् भित्तौ प्रसारिताङ्गं तु व्यायामं कारयेन्नरं बलार्थं च निषेवेत
नस्यं वस्ति विधिं तथा स्निग्धान्यन्यानि च तथा रसदं पानकानि च आहारेऽधिष्ठिताः प्राणाः प्राणे योग्याः प्रतिष्ठिताः तस्मात् योग्या प्रसिद्ध्यर्थमाहारे यज्ञवान् भवेत् अशुद्धकायं प्रक्रान्तम् अतीव क्षुत्पिपासितम् अधिपीतं तथा भुक्तं व्यायामं नैव कारयेत् गात्रैश्चतुरश्रेण वक्षसा व्यायामं कारयेत् धीमान् नरमङ्गक्रियार्थिना एवं व्यायामसम्बद्धौ कार्यश्चारीकृतो विधिः अत ऊर्ध्वं प्रवक्ष्यामि मण्डलानां विकल्पनम् इति भारतीये नाट्यशास्त्रे चारीविधानं नाम दशमाध्यायः समाप्तः। धन्यवादः।